आग्रहेण छंद एव त्रिष्टुप छंद इत्यनेन त्र्यंबक अर्थात् अस्य मृत्युंजय मंत्रस्य ग्रहणं भवति। अथा विवक्षे महितस्य मंत्रस्य अनुष्टुपः संग्रहतो विधानं ऋष्यादिकैरङ्गपदैर्यथावत् दीक्षा जपा च हवनक्रमेण। अस्य मंत्रस्य ऋषि वशिष्ठः, अनुष्टुप छंदः, रुद्रः देवता और त्र्यंबक पदादिकः स्यात् मनुना अमुनैव षडङ्ग कृप्ति इह कथिताः। तो त्र्यंबक इत्यादित्य तत्र चत्वारि एव सन्ति। तो पंचमः षष्ठः वा त्र्यंबकम् अंगुष्ठाभ्यां यजामहे तर्णीभ्यां नमः, सुगन्धिं मध्यमाभ्यां नमः, पुष्टिवर्धनं मुनाङ्गाभ्यां नमः। एवं कराङ्गन्यासः हृदयादिन्यासः स्वयमेव वहनीयः। तो यद्वा त्र्यंबक पदादिकः तत्र त्र्यंबकं यजामहे इति एकं पदं तत्र एकं तत्तु न भवति। अतएव त्र्यंबकम् इति एकं पदं भवति। त्र्यंबकम् इति त्र्यंबकं पदपाठेऽपि त्र्यंबकम् इति एक एव पदं स्वीकृतम्। त्रिभिः स्तुवर्णैर्हृदयं शिरश्च चतुर्भिरष्टाविरथो शिखा च उक्तं नवारणैः कवचं तथाक्षि पंचारणकं त्र्यंबकम् अस्त्रमाहो। तो त्र्यंबकम् इत्यनेन षडङ्कृतिः त्रिभिः वर्णैः यजामहे त्र्यंबकम् इत्यादिभिः हृदयं शिरः शिखा कवच नेत्र अस्त्र एतेषाम् अत्र न्यासः भवति। और प्राग प्रत्येक याम्य सौम्ये शिरसि च वदनो रोगलम स लो रो वदनो रोगलाम से शुनाको। शिरसि आदौ प्राग प्रत्येक सौम्येति दिशासु त्र्यंबकम् इति मन्त्रेण न्यासः क्रियते, दिग्बन्धः क्रियते। शिरसि वदने उरौ और गलांसा गले अंशस्कन्धयोः नाभौ हृदयदेशे पृष्ठे कुक्षौ शिवगुदयोः अत्र शिष्णगुदयोः उर्मूलान्तयोः अस्य न्यासः क्रियते। जान्वोः तदवृत्तयुगमस्तनतटयुग पार्श्वेषु पार्श्वेषु पत्पाणिनासा शीर्केषु अपि ऊर्ध्वतोरणैर्न्यसतु पुनरदस्तोऽपि मन्त्री तथोर्ध्वं। जानोः उर्वृत्ते उर्वृत्ते स्तनयुगे तटे अर्थात मूले युग पार्श्वयुगे पाणी नासा शीर्ष इत्यादिषु एतेषां वर्णानां न्यासः क्रियते। चरणाग्र संधिगुह्याधारो दरहृदयगन्धरासु पुनः। तदनन्तरं चरणे चरणस्य अग्रभागे प्रपदे तत्र संधि गुह्ये मूले और आधारे उदरे हृदये कंधरे कंधरे स्कंधयोः बाहुवोः संध्या ग्रीष्टौ संध्यस्य औष्ठघ्राण संध्यग्र आस्य मुखम औष्टम औष्ठयुगलं घ्राण दृक् दृक् चक्षुषी श्रुतिः इति कर्णयोः और शीर्षे वर्णान्यस्य त्रि अं बगम इत्यादि एकैकेन वर्णेन एवं न्यासः भवति। पूर्वोर्जानौ पदयोः पदैश्च मनुविक्रमेण विन्यसेत। वशिष्ठादिक्रमेणैव अंगन्यासं समविष्टादिक्रमाख्यं वशिष्ठ ऋषे नमः शिरसि अनुष्टुप छंदसि मुखे और त्र्यंबक इत्यादि देवता हृदय एवं भवति। हृदयादिन्यासः न्यासं विधाय तदनन्तरं घटस्थापनं भवति। अच्छस्वच्चारविन्दस्थितिरुभयकराङ्कस्थितं पूर्णकुम्भं पुनः घटपूर्णमयि भगवतः मृत्युञ्जयस्य ध्यानम्। अच्छः स्पष्टं श्वेतवर्णं गौरवर्णं भगवान् भवति। अरविन्दस्थितिरुभयकरा अरविन्दे अर्थात् तस्य अरविन्दोपरि उभयकराङ्कस्थितम् उभय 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 दूर्भ्यां पूर्णकुंभम आददानः और अपरेभ्यः वेद सेद पुस्तकम अक्षमाला और निजकर कमलाभ्यां घटौ नित्यपूर्णौ घटौ निजकर कमलाभ्यां धारयन् भगवान् मृत्युंजयः एवं ध्यायते। द्वाभ्यां तौ च स्रवन्तौ शिरसि श्रीकला बन्धुरे प्लावयन्तौ। तो एका उत्संगे वर्तते और द्वभ्यां स्वशिरसि आत्मानम् अविषिञ्चन् भगवतः मृत्युंजयस्य ध्यानं क्रियते।
देहं देवो दधानः प्रतिशतु विशदा कल्पजातः श्रियं वः यस्य परार्थं जपे सति यजमानाय एवं मंगलमहं देहो देहं प्लावयन्तौ देहं द्विभिः शशिकलाबन्धुरे स्वशिरसि प्लावयन्तं शशिकलाबन्धुरे अत्र शशिकलाबन्धुरे जटा इत्यस्य उपलक्षणं यतोहि शशिकला जटायां खचितं भवति। शशिकलाबन्धुरः स्वशिरसि जटां द्विभिः अविषिञ्चन् भगवान् मृत्युञ्जयः ध्यायते। मारणवश्यादि कर्द्रियायुः क्षयत्वसम्भवात् अत्र यस्य पूर्वम् अस्य अवान्तरभेदः भवति यत् प्राक्तने श्लोके तिष्ठुपित्यस्य प्रयोगविधाने मारणवश्य इत्यादि इत्यनेन आयुषः क्षयः भवति आयुः क्षीयति वियति तो तत्र क्षयत्वसम्भवात् आयुः कृतं मन्त्रं वक्तुमारभते इति 31 अत्र किं भवति ग्रन्थसन्दर्भः अध्याये तस्य संगति पर्वापर्य संगतिः वर्तते यतोहि मारणमोहनादिषु प्रवृत्त्याः आयुः क्षीयते अतएव तस्य प्रायश्चित्तार्थम् अपि मृत्युञ्जयमन्त्रस्य विनियोगः जपः होम इत्यादिकम् अभिधीयते मंत्रो तदोर्थमिति प्रणवशक्तिप्रसादयोग उक्तः ओम बीजं ह्रीं शक्तिः अत्र प्रासादयोगः केषां सः अपि प्रासादः भवति हौम् इति बीजप्रासादः भवति किन्तु अत्र प्रासाद इति हिरण्यलेखा एव प्रासादमन्त्रस्य पर्यायत्वेन स्वीक्रियते तेन पद्मपादाचार्यवर्येण मन्त्रविदिति पञ्चाक्षर प्रणवशक्तिबीजयोगः सूचितः तो पंचाक्षर प्रणव शक्ति बीजः सूचितः पंचाक्षरे पंचाक्षर प्रणवः भवति नमः शिवाय इति प्रणवः भवति अकार उकार मकार नाद और तदनन्तरं बिन्दुः नादः और शक्ति बीजः भवति हृल्लेखा अनेन मंत्रस्य मंत्रो तदोर्थम प्रासादोक्ते च पीठे गव्यैर्वा दुग्धतरुकषायैर्वा सम्पूर्य कलशमस्मिन् महेशमावाह्य पूजयेद भक्त्या प्रासादोक्ते अत्र प्रासाद प्रकरणे प्रोक्ते अत्र पूर्वं कः आसीत् 28 कस्मिंश्चित् पटले प्रासाद पटलम् आसीत् तस्मिन् पटले यथा गव्यैः पीठं निर्माय पीठे दुग्ध तरुकषाय दुग्धतरुः भवति क्षीरवृक्षः यस्य छेदनेन क्षीरं निस्सरति तद्भवति दुग्धतरुः तस्य पर्णेभ्यः कषायं निर्माय तेन कलशं सम्पूरयेत् तो तस्मिन् कलशे महेशम् आवाह्य भक्तिपूर्वकं पूजनादिकं विधाय अङ्गैराद्यार्गाद्ये पुनरावृत्ति अष्टभिर्द्वितीया स्यात् प्रथमावृत्तिः भगवतः महेश्वरस्य ये किं भवति चतुर्भुजः वेद अक्षमाला और पूर्ण कुंभम दूरभ्यां धारयन् तेन आत्मना शिरसि अविषिञ्चन् भगवतः मृत्युञ्जयस्य ध्यानं कुर्यात् अनन्तरं भवति प्रथमावरणे हृदयशिराशिखा कवचनेत्र ओम तत्सद्ब्रह्मणे नमः अस्त्र इत्यादिकम् पुनरावृत्तिरष्टभिर्द्वितीया स्यात् अष्टावृत्तिभिः अग्रे वक्ष्यमाण द्वितीयावृत्तिः अर्काद्यैः सूर्यचंद्र कुज बुध गुरुः शुक्रः शनिः राहुकेतुं व्यवृत्य अष्टौ एव सन्ति दिशश्चापवज्राद्यैः तदनन्तरं दिक्षु विदिक्षु इन्द्रादीनां दिक्पालानाम् और तेषां वज्रादि आयुधानां भवति पञ्चमावृत्तिः अर्केन्दुधरणि अंधकेन्दुधरणि तोया नलैर्भियदात्मसंज्ञकास्ते च आनुष्टभमित्यष्टावरणं प्रोक्तं विधानवरमेवं अष्टारणैः आनुष्टुपम् इत्यावरणं प्रोक्तम् आनुष्टुपं भवति पंक्ति पंचाक्षरः तो पंचाक्षरे किं भवति अर्घ इंदु चंद्र सूर्य धरणि तोय अनल वेदात्मसंज्ञकास् अत्य संक्षिप्तः अर्थः भवति
भूमिरापो नलो वायु खम मनो बुद्धिरेव च अहंकार इतीयं में भिन्ना प्रकृतिरष्टग। तो अहंकार इतीयं में मन बुद्धि मनः भवति चंद्रमा बुद्धिर्भवति सूर्यः और तस्य अभ्यंतरे यजमान मूर्ति एवं अष्टविधा अष्टधा परिणतम परमेश्वरं मृत्युंजयं भगवन्तं मृत्युंजय भट्टारकं ध्यायमानः तस्य यंत्रस्य भवति अष्टमः आवरण। और आसाम शक्तयः सन्ति रमा राका प्रभा ज्योत्स्ना पूर्णा उषा पूर्णी सुधा विश्वा विद्या सिता प्रज्ञा प्रभुआ वा क्वचित् प्रभवी इति प्रभवी इति पाठः अन्यत्र प्रसिद्धं सारा संध्या शिवा निशा आर्द्रा प्रज्ञा प्रभा मेधा कांति शांति धृतिर्मतिः धरोमा धरा उमा पावनी पदमा शांता अमोघा जया अमला द्वात्रिंशदिति निर्दिष्टा शक्तयो अनुष्टुभः क्रमात्। द्वात्रिंशत् यदो अक्षराणि द्वात्रिंशदक्षराणाम् अनुष्टुप् छन्दः भवति। तो एकैकस्य अक्षरस्य अर्थात् एकैकस्य एवं अस्य संगतिः त्रि इत्यस्य राम अम्ब त्रियम् अम्ब इत्यस्य राका कम् इत्यस्य प्रभा य इत्यस्य ज्योत्स्ना जा इत्यस्य पूर्णा जा मा इत्यस्य उषा हे इत्यस्य पूर्णी जामहे सु इत्यस्य सुधा एवं अन्यत्रापि अग्रेपि योजनीयम्। यदि परिपूज्य महेशं कलशजलैः समभिषेचयेत शिष्यं यस्य शिष्याय यस्मै शिष्याय त्र्यम्बकमन्त्रस्य दीक्षा दीयते तस्य अष्टावरणपूजादिकं विधाय तदनन्तरं तेन जलेन शिष्यम् अभिषिञ्चेत् तदेव भवति प्रथमाभिषेकः। कनकांशुकरत्नाद्ये कनक अंशुकरत्नाद्यैर गुरुमपि परिपूज्य मनुमतः शिष्यैः मनो मंत्रस्य सिद्ध्यर्थं शिष्यः अपि गुरुं कनक सुवर्णादिभिः अंशुकये किं भवति अंशुकः उत्तरीय इत्यादिभिः वामवस्त्रादिभिः तादृभिः गुरुम् अपि परिपूज्य पूजनादिकं कृत्वा अस्य शिष्यस्य मनोः सिद्ध्यति। प्रजपेत लक्षावृत्त्या द्रव्यैर्जुहुया जपावसाने च अत्र लक्षावृत्तिः अस्य विधीयते एकलक्षावृत्तिः तद्भवति दीक्षाङ्गत्वेन। पुरश्चरणं भवति 32 अक्षरः किन्तु अत्र लक्षावृत्तिः भवति। प्रजपेत लक्ष्यावृत्त्या द्रव्यैर्जुहुया जपावसाने च बिल्वपलाशो खदिरवटसिद्ध्यार्थ दौग्धदुग्धानि दधिदूर्वेति दशैतानि याज्य समेतानि होम वस्तूनि। 1 लक्ष जपम विधाय दधि बिल्व पलाश खदिर पट दुग्ध दौग्ध दुग्धानि दधि दूर्वा एतानि भवन्ति 10 होम वस्तूनि। प्रतिदेवता होमवस्तूनि संख्या एक एव वर्तते। यथा 10 होमवस्तूनि गणपत्यागे भिन्नाः सन्ति दिव्याः पूजने भिन्नाः सन्ति। अत्र त्र्यम्बक इत्यस्य यद्वा मृत्युंजय मंत्रस्य होमे भिन्नाः सन्ति तत् पृथक् एव ऊहनीयम्। भवति नरः सिद्धमनोः मन्त्रेण च कर्मकर्ता स्यात्। अनेन मन्त्रेण सर्वं यत्किमपि साधयति निग्रह प्रायशः अस्य मन्त्रस्य अनुग्रह एव प्रयोजनं भवति। सिद्धमन्त्रः एवं मन्त्रं साधयित्वा नरः सर्वकर्मकर्ता स्यात्। अनेनैव मन्त्रेण सम्पूर्णं साधितुं शक्नोति। बिल्वैरयुतं भूत्वा महतीं लक्ष्मीम् अवाप्नुयात् विप्रः। बिल्वपत्रैः 10,000 जपेन महत् धनस्य बहुधनं प्राप्यते। और तावद्भिः 10,000 द्विजवृक्षैः पलाशवृक्षैः ब्रह्मवृक्षैः यदि हूयते समिद्भिः तर्हि पुष्कलाम् अवाप्नोति श्रियं तेनापि बहु लक्ष्मी प्राप्तिर्भवति लक्ष्म्याः प्राप्तिर्भवति। खदिरेण तेजः बल पुष्टि इत्यादीनि प्राप्यन्ते। न्यग्रोध समिद्भिः अयुत समिद्भिः होमेन होमाद धनधान्य समृद्धिं वेति न चिरेण झटिति। अयुतं तिलैः प्रजूभन् अपमृत्योः पाप्मनो विमुक्तः स्यात्। 10,000 तिल होमेन अपमृत्युः नश्यति और अंत सर्वान्ते
मोक्षः भवति। सिद्धार्थायुत होमैर्वैरिणम् अपमृत्युमपि विनाशयति। अयुत होमैः सिद्धार्थः भवति। सिद्धार्थः कर्तृद्रव्यविशेषः भवति। बॉबी भट्टी सिद्धार्थः इत्यस्य जी त्रयस्त्रिंशत्प्रलः पठ्यते स्मरेत्। चतुस्त्रिंशत् दुग्धहुतात् शान्तित्या परप्रतया नश्यन्ति श्रियं लभ्यते यदि होमतो अन्नवान् स्यात् तन्बलनकरं च तद्वदन्ति उरा दूर्वायुधेन जुह्वन्नो रोगान् निर्वाच्य सर्व अपमृत्युं गर्वीरधीरब्दानां विप्रवा सर्वथा सुखं जीवेत् निजन्मदिने पयोऽन्धका वा तदवीर्यात्रितैः पयोघकाक्तैः जूयात्कृतं च विशन्ति यः स लभेद् आयुलोगितां चिरात् काट्मर्यदारुसमिदां त्रिशतं समेत तर्कीपयो तथैतं त्रिदिनं जुहोतु विप्रान् प्रपर्पितश्च गुरून् परिपूज्य सन्न्यद्दीर्घं विमुक्तगदमायर्वाप्तुकामः आप्तकामः पुनः पठ्यताम्। प्राप्ति सिद्धार्थः इदानीं सहसा न स्फुरति। सिद्धार्थायुत होमः सिद्धार्थः दुग्धम् एव तावत् लिखितम्। दधिहवनेन सिद्धार्थः दधिः सिद्धार्थ अयतु होमैः वैरिणम् अपमृत्युमपि विनाशयति। पयसा हुतेन परमा सिद्धार्थः सिद्ध पायसम पायसेन पायसेन किं भवति अपमृत्यु वैरी इत्यादीनां नाशः भवति। और निजजन्मदिने पयसा अन्धसा शतवीर्यात्रितये पयोक्तघृतार्तैः 120 च जुह्या तेन आयुः आरोगितां प्राप्नोति। काश्मरीयदारुसमिदां कश्मरी इति वृक्षस्य समिधाम् आदाय 300 परिमितं समिधा समिधा यदि होमः क्रियते तर्हि पयोन्नसहितं 3 दिनं यावत् होमेन विप्राणां भोजनं गुरूणां परिपूजनम् इत्यादि होमांग कृत्यान् सम्पाद्य विमुक्तगदः रोगादिभ्यः विमुक्तः और तस्य दीर्घायुत्वं नात्वा चारकमुखं वसी प्रतिदिनं पर्वसु स्नानं विधाय सूर्याभिमुखः तिष्ठन् त्र्यम्बकमन्त्रस्य 1,000 जपेन यदि दुग्धस्य दशांशहवनं क्रियते सः तस्य आयुष्यं दीर्घायुत्वं भवति और महतीं लक्ष्मीं प्राप्नोति। लाजा होमेन कन्यायाः कृते इच्छित अभीप्सितवरस्य प्राप्तिर्भवति। त्रिमधुरदुग्धवृक्षेभ्यः वृक्षाणां समिद्धोमेन सर्ववर्णीयाः साधकाः ब्राह्मणक्षत्रियादयः साधकस्य वशंवादिनः भवन्ति। यतः परं सदाक्षरमन्त्राधिदेवतानां प्रार्थना। तो ये प्रथमे गायत्री, द्वितीये त्रिष्टुप, चतुर्थे तृतीये अनुष्टुप। तो एतेषां त्रिस्रीणाम् आहत्य अपि त्रयाणाम् आहत्य अपि अनुष्ठानं भवति। तो आहत्य अत्र एक सहस्र शताक्षर विद्या भवति। आहत्य शताक्षराणि भवन्ति। गायत्री वर्ण परिपूर्ण तनुष्य विशिष्ट महिमा महितः कृशानुः आनुष्टभाक्षर समय रुचिः शशांको दत्यः समुद्यतममी परिवांछितं वः। गायत्र्याः परिपूर्णतनुश्च भानुः गायत्र्या परिपूर्णतनुश्च भानुः त्रिष्टुप विशिष्ट महिमा सहितः कृशानुः। त्रिष्टुप इत्यनेन कृशानुः अर्थात् अग्निः, अनुष्टुप इत्यनेन सूर्यः, चंद्रमा और गायत्र्या
सूर्यः। तो एवं त्रिभिः तत्र मन्त्रः संहितायां वर्तते। त्रीणि ज्योति गुंसि सचते सखोडसि। त्रीणि ज्योतिषि अग्नि, सूर्य और चंद्रमा एव सन्ति। दद्यः दद्युः समुद्यमतममी परिवाञ्छितं वः। तेभ्यः शताक्षरा गायत्री त्रिष्टुप् अनुष्टुप् एतान् आहत्य या शताक्षरा विद्या निर्मीयते सा शताक्षरी विद्या भवते अनुष्ठात्रीणां कृते यद्वा यत्निमित्तम् अनुष्ठानं क्रियते तेषां कृते परिवाञ्छितं दद्युः। दद्यः दद्यात् एभिस्त्रिभिर्मनवरैः सुशताक्षराख्यो फलाप्तिदकामधेनुः प्रोक्तो हिताय जगतां मुनिभिः कृपार्द्र चित्तैर्यथोक्तमतसंग्रहतो वदामि। तो अस्य ऋषि छंद विनियोग और अनुष्ठान पद्धति ही शताक्षर मंत्रस्य केषाञ्चित् काचित्सु त्रिपुरातापनी इत्यादि उपनिषत्सु तुरीय पदम आहत्य भवति अष्टोत्तर शताक्षरी विद्या। किंतु अत्र प्रपंचसारे केवलं शताक्षरी एव तावत् मीमांसिता। ऋष्याद्या पूर्वोक्ता त्रिविधा त्रयोदशभिर्वर्णैः। पूर्वोक्ता ऋषयः गायत्र्याः विश्वामित्रः, त्रिष्टुप् इत्यस्य कश्यपः और अस्य वसिष्ठः। नयनं पंचदशार्णैः पठ्यतां निवालन। नयनं पञ्चदशार्णं ससप्तदशभिः दशभिरक्षरमङ्गविधिः विन्यासं च मनूनां मन्त्रज्ञापूर्वत्क्रमात् कुर्यात्। मर्तव्याखिललोकवर्ती सततं यज्जङ्गमं स्थावरं व्याप्तं येन च यत्प्रपञ्चवीतं मुक्तिश्चेत्सिद्धिदा। यद्वाचा प्रणवत्तिवेदगानं कृत्यादि यद्गीयते तद्वाकाङ्क्षितसिद्धये तु परमं ज्योतिश्रेयोत्तमः। लक्ष्या यतो जपविधि शताक्षरस्याः अथ होमविधिरुक्तः अयुतविधिको द्रव्यं दोग्धान्नं तर्पिता समादित्वं पौरपीते पूजा प्रोक्तै अङ्गीत्मावत्ति प्रदा प्रह्लादिन्याद्याधिकृतः प्रोक्ता क्रमात्मावृत्तया। श्लोक संख्या किं वर्तते? सौरपीठे पूजा प्रोक्तैरङ्गैः समावृत्तिः प्रथमावृत्तिः भवति सूर्यपीठे प्रह्लादिन्यादिभिः शक्तीनां पूजनम्। अस्य जपः एकलक्ष जपः 10,000 होमः तदनन्तरं तर्पणमार्जन इत्यादि स्वयमेव पूजनीयम्। सौरे पीठे पूजा प्रोक्तैरङ्गैः समावृत्तिः प्रथम सौरपीठे सूर्यमण्डले अत्र प्रथमावृत्तिर्भवति और द्वितीयावृत्तिर्भवति। और शताक्षरी विद्यायाः आवरणपूजायां सर्वादौ अष्टदलकमलं निर्माय दशावरण सूर्यपीठस्य पीठात्र उपयुज्यते। तत्र दशारः सूर्यपीठे द्वादशादिकी प्रसिद्धं अत्र टीकायां दश एव तत् तावत् लिखितम्। तस्य पीठस्य मध्ये परं ज्योतिः स्थाप्यते। तस्मिन् प्रथमावरणे गायत्री त्रिष्टुप् अनुष्टुप् त्रिभिः और अंगमंत्रेभ्यः, द्वितीयावरणे गायत्र्याः 24 शक्तिभ्यः, लादिनी प्रभा नित्या विश्वम्भरी विलासिनी प्रभावती तथा शांता, तृतीयावरणे कांता दुर्गा सरस्वती विद्या विशाला ईशा व्यापनी विमला, चतुर्थे आवरणे तमोपहारिणी सूक्ष्म विश्वयूनी जयावहा, पदमालया पराशोभा पद्मरूपा इति शक्तीनां पूजनं भवति। अस्य उपरि मन्ये एव मन्त्रिवरः व्याहृति अनन्तरं जपामृत्युञ्जय मंत्रयोगः उक्तः। अच्छा, अग्रे संवाद सूत्रमारव शताक्षर मनोरयं क्रमः उदीरितः संग्रहात् भजेद अमुमतन्द्रितो दिनश एव मंत्रीरः अस्य प्रतिदिनम् अस्य जपं कुर्यात्। दिनशः अभीष्टफलसिद्धये श्रेयसस्य दीर्घायुषे अप्यशेषजनरञ्जनाय चिरमिन्दिरावाप्तये।
क्वचित् एवं पद्धतिः वर्तते। संध्यायां यतष्टोत्तर यावत् संध्या गायत्री जप्यते तस्य दशांश सदाक्षरी अपि जप्यते। यदा प्रतिदिनं एकसहस्रजपः क्रियते गायत्र्याः, अर्थात् प्रातःकाले सप्तशत, सायं संध्यायां शतत्रयम् एवम् आहत्य तो तत् एकमाला अस्य शताक्षरी इत्यस्य अवश्यमेव जपनीयम्। यदि एकमाला गायत्र्याः जप्यते तो अस्य दशांशं 10 वारं शताक्षरी विद्यायाः जपः क्रियते। तो एवं, किन्तु ये सर्वत्र नियमः नास्ति। अत्र स्वतन्त्रोपास्तौ जप्या सदाक्षरी स्यात् इह परलोकप्रसिद्धये दिनशः प्रतिदिनं व्याहृत्योपेता प्रणवव्याहृति पूर्वम् अस्य शताक्षरी मन्त्रस्य जपं करणीयम्। तो अनुदिनमगशान्त्यै संयतात्मा सहस्रं प्रतिजुहतु तिलैर्वा मन्त्रविदमासमेकम् अपि दिनकरसङ्ख्यान् भोजयीत द्विजातीन् विविधरसविशिष्टैर्भक्तितो भोज्यजातैः। तस्य मन्त्रस्य प्रतिदिनम् अघशान्त्यै पाप्मनां प्रशमनार्थं ये उपरि किञ्चित् अधिकं वर्तते। सौरपीठे पूजा प्रोक्ताङ्गैः समावृत्ति प्रथमावृत्ति सौरपीठे, द्वितीय प्रह्लादिन्यादिभिः गायत्र्याः और अस्य त्रिष्टुप मन्त्रस्य यद्वा जागत मन्त्रस्य या अनुष्टुप मन्त्रस्य शक्तिभ्यः तत्र एकैकक्षरस्य या शक्तिः वर्तते तान् आदाय तेभ्यः द्वितीय तृतीय आवरणे पूजनं क्रियते। शताक्षरमन्त्रसमर्जना निगदितेह दशावरणायुधैः प्रभजताम् अभिकाङ्क्षितसिद्धये निखिलसंसृतिमोक्षपदाप्तये। तत्र निखिलसंसृतिमोक्षस्य मुख्यं फलं भवति मोक्षः। संसृति चक्रात् मोक्षः अस्य मुख्यं फलम्। अस्य मुख्यं फलं दृष्टफलं तु अन्यत्र यत् अभिकाङ्क्षितसिद्धये इत्यादिकम्। दुग्धाक्तैर्जुहुयात् सहस्रमवृता काण्डेषु दीर्घायुषे दूर्वाणां तिसैरिस्तथा घृपया रिक्तैः घृतेन वा। तो अमरबेल इत्यस्य कान्तैः अमृता नाम लता अमरबेल इति देशभाषायां वर्तते। अमरबेल तस्य क्वचित् ये मूलं न भवति, तो उपरि वृक्षेषु एव आरोहति। तस्य काण्डैः दुर्वादलेन घृतपयासिक्तेन घृतेन किं भवति, लक्ष्म्यै कोकनदैश्च लक्ष्मी तत्र दुग्धात् तत्र दीर्घायुष्य कामः दुग्धाक्तैर्सहस्र अमृताकाण्डैः होमं कुर्यात् सहस्राक्षरी। दुर्वाणां त्रिकाण्डे दुर्वायाः त्रितयै तथा घृतपयसिक्तेन घृतेन दुर्वादलेन दीर्घायुष्यकामः और तत्र मोक्षकामः दीर्घायुष्यकामः त्रितये घृतपयसिक्ते घृतेन दुर्वाणां काण्डैः होमं कुर्यात्। तत् त्रितये इत्युक्ते त्रिसहस्रम् इत्यत्र एवं अस्य अर्थः लगति। लक्ष्मी कोकनदैश्च शोणऋषिभिः कोकनदनावृक्षस्य रक्तकोकनदवृक्षेभ्यः कोकनदनामवृक्षविशेषेभ्यः ये कोकनदेकस्तु सुवर्णं भवति, अपरः भवति लक्ष्मी कोकनद नाम वृक्षेण नाम पुष्पेण रक्तवर्णेन लक्ष्म्याः प्राप्त्यर्थं सदाक्षरा गायत्र्या होमः क्रियते। उत्पलकैः रक्तकमलेभ्यः तदहनि विकचैर् भैरवैः प्रसूनैः बिल्व प्रसूनैः पुष्पैः विकचैः बैलवैः प्रसूनैरपि विकचैः तस्य कच उपरि तस्य उपरि भागं निस्सार्य विकचैर् रक्तैर् उत्पलकैः विकचैः
अच्छा, रक्तकमलः बिल्वपुष्पेभ्यः विकचैः विकसैः श्रोणर्जीवी कोकनदैः कोकनदः भवति रक्तकमलम् और बिल्वपुष्पेभ्यः होमेन आयुष्यं भवति और कोकनदेन भवति लक्ष्म्याः प्राप्तिः और रक्तकमलेभ्यः और विकचैः बिल्वैः रक्तकमलेन और बिल्वपत्रेण यद्वा बिल्वपुष्पेभ्यः होमेन लक्ष्मी प्राप्यते। अनुदिनमगशान्ति प्रतिदिनं संयतात्मा सहस्रम् अस्य तिलादिभिः होमं कुर्यात् दिनकरसङ्ख्यां 12 ब्राह्मणान् भोजयेत् और विविधर्षविष्टैः तेन मन्त्रस्य सिद्धिर्भवति। प्रतिदिनं जप्ते सति श्री समृद्धिर्भवति शतायुः जीवति सर्वान् कामान् अवाप्नोति और सर्वं साधयते और इहलोक परलोक प्रसिद्ध्यर्थम् अपि शताक्षर्याः जपः क्रियते। तत्र प्रणवाद्यन्त शताक्षरी भवति तत् सर्वेभ्यः ज्ञातमेव सर्वान्ते भूर्वस्वरोम् इति लिख्यते। आदौ भूर्वस्वैः पठित्वा गायत्रीमुच्चार्य तदनन्तरं जातवेदस तदनन्तरं त्र्यम्बकं तदनन्तरं भूर्वस्वरोम् इति इत्यस्य जपः क्रियते। अस्य जपेन पुष्टिर्भवति दीर्घायुर्भवति मोक्षः भवति। यदि उपद्रवाणां शान्त्यर्थम् अपि सदाक्षरमन्त्रस्य जपः विधीयते मनुममोऽथ शान्त्यै तत्पदाद्यं प्रजप्यात् तत्पदाद्यं गायत्री गदगणरहितायाप्यायुषे नुष्टुवाद्यं विमनमतिरराति ध्वंसने तृष्टुवाद्यं दिनमनुदिनवक्त्रे वत्सरं संयतात्मा। तो प्रतिदिनं निर्मलबुद्धिः साधकः सन् संध्याकाले शान्त्यर्थं शताक्षरमन्त्रस्य रोगमुक्त्यर्थं शत्रुनाशार्थं जातवेदस और रोगमुक्त्यर्थं त्र्यम्बकम् और शान्त्यर्थं तत्सवितुर्वरेण्यम् इत्यादीनां जपं कुर्यात्। ये सदाक्षरमनोरयं क्रमः उदीरितः संग्रहः भजेदमुमतन्द्रितो दिशा दिनशयैव मन्त्री रहसि एकान्ते यस्य जपः क्रियते अभीष्टबलसिद्धये सुयशसे च दीर्घायुषे अपयशे च जनरञ्जनाय चिरमन्दिरावाप्तये। एवं भवति कलाक्षरविधानं। तदनन्तरं संवादसूक्तविधानं भवति। संवादसूक्तं क्वचित् संज्ञानसूक्तं क्वचित् संवादसूक्तम् अस्य ऋषिः संवननः अत्र प्रपञ्चसारी संबलन ऋषिः इति भवति। तत् सम्प्रदायभेदेन तत् तन्त्रागमभेदेन पृथक् पृथक् भवति। अत्र संवनन भेद संबलन इति स्थाने संवनन यद्वा संवलन एव ऋषिः अस्य अस्मिन् ऋचाः सन्ति पञ्च ऋचाः सन्ति आसाम् अध्ययनं श्वः भविष्यति। रमते स्वयमव्यक्ता त्रिपुरा व्यक्तिमागता तत्पत्रय विनिर्दिष्टा वर्णशक्तित्रयात्मका। अव्यक्ता अर्थात अव्यक्ता या स्व तत्र बिंदु नाद इत्यादि रूपेण या अनभिव्यक्ता परमेश्वरेण अविनाभाव अखंड सामरस्यापन्ना भगवती सा अव्यक्ता त्रिपुरा व्यक्तिम आगता रमती। व्यक्तिम आगता अर्थात सा मूर्त रूपा वामा ज्येष्ठा रौद्री अंबिका इत्यादि क्रमेण स्वात्मानं विभरति और तत्वत्रय विनिर्दिष्टा वर्णशक्ति त्रयात्मका। तो तत्वत्रयम्
वर्णशक्तित्रयम् इति अस्याः भगवत्याः तत्र अभिव्यक्तं रूपं वर्तते। एकाकिनी अद्वितीया सती महासुरत्तारूपा इति पूर्वतरम् आसीत् इत्यादितम् अस्माभिः। अस्य किञ्चित् तत्त्व अस्य ऋजुविमर्शिनी मते तत्त्वत्रयविनिर्देशः आत्मविद्याशिवाख्यं तत्त्वत्रयो आत्मतत्त्वं विद्यातत्त्वं शिवतत्त्वम्। अत्रापि सम्प्रदायभेदेन आत्मतत्त्वं तत्र भवति। एकतत्त्वविधाने आत्मतत्त्वं भवति। एक आत्मतत्त्वं भवति पृथिवीम् आरभ्य और शक्तिपर्यन्तम्। मायान्ततत्त्वे सद मायापर्यन्तं भवति आत्मतत्त्वं, शक्तिपर्यन्तं भवति विद्यातत्त्वं, शिवः भवति शिवतत्त्वं। तत्तत्रयविधाने पुरुषपर्यन्तं भवति आत्मतत्त्वं, प्रकृतिपर्यन्तं पुरुषपर्यन्तम् आत्मतत्त्वं, मायापर्यन्तं विद्यातत्त्वं, विद्यामारभ्य शिवपर्यन्तं शिवतत्त्वं। तो तद्रूपतया आत्मविद्या शिवाख्यं तत्तत्रयं तद्रूपतया शक्तिता वर्णशक्तित्रयात्मिका वर्णत्रयात्मिका शक्तित्रयात्मिका च। वर्णानां त्रितयी अत्र संभवतया यत् बीजा त्रितारी और बाला इत्यस्य वर्णत्रयं यद्वा अकार उकार मकार इति वर्णत्रयम्। शक्तित्रयात्मिका च। अयमेव अर्थं विवेचयति अमुमेव अर्थं विवेचयति वाग् इति। वागीश्वरी वाग्भवाधिष्ठात्री ज्ञानशक्तिः विद्याप्रवर्तकत्वात् वाग्भवे बीजे वाग्भव अहंकारी मोक्षरूपिणी विद्यारूपतया अमृतत्वप्रकाशिनी यदरहस्यं विद्यया अमृतमश्नुते अविद्यया मृत्युक्तिरिति अविद्यया अमृतमश्नुते इत्यत्र विद्या अच्छा द्वितीया कामकला कामराज बीज सारभूता कामकला कामरूपा महाचमत्कार रूपा क्रियात्मिका क्रियाशक्ति पराव्यापिका इच्छाशक्ति शिवरूपिणी परमशिव सामरस्य रूपिणी इत्यर्थः। तो कामरूपा महाचमत्कार चमत्कार विश्रांति आनंद पर्यायः चमत्कार रूपा क्रियात्मिका क्रियाशक्ति रूपा पराव्यापिका इच्छाशक्ति तद्भवति कामकला रूपिणी शिवरूपिणी परमशिव सामरस्य रूपिणी। एवं अस्य अर्थः एवं देवी त्रक्षरा तो पर महात्रिपुरसुंदरी पारंपर्येण विज्ञाता भवबंध विमोक्षिणी। महात्रिपुरसुंदरी त्रक्षरा विद्या पारंपर्येण ज्ञायते गुरुशिष्यपदेनैव स्वयमेव सखा गुरुः अपि यस्य त्रिपुरुषपरम्परातः यो अर्थः स्वीक्रियते स एव अर्थः तेन उपादेयः। ग्रन्थेषु अधीत्य यद्वा कस्मिंश्चित् प्रसंगे यस्य एवम् अर्थः भवति इति मा भूत्। अत एव प्रोक्तं पारंपर्येण विज्ञाता भवबंध विमोक्षणे। अन्यथा पारंपर्यविहीनास्ते मंत्राश्युस्वर शरदभ्रवत्। पारंपर्यं यदि नास्ति तेषां मंत्राणां कश्चित् मंत्राणां वीर्यं न भवति। परंपरायाः फलं भवति। पारंपर्यम् इति परंपरम् इति अस्य अर्थः भारतमञ्जरीकारेण परिमल इति टीकायाम् अतीव निपुणं प्रतिपादितम्। अस्यायमर्थः एवं सामर्थ्ययुक्ता त्रिवर्णात्मिका त्रिपुरसुंदरी एवं विशिष्टा इयं त्रैपुरी विद्या सतसंप्रदाय विज्ञाता कार्यकरी अर्थात संविच्छिन्न संप्रदाय केषाञ्चित् मते केचन एवं विधानां मन्त्राणां साधनं कुर्वन् य एनं मन्त्रं जानाति स सर्वेषां मन्त्राणां उपदेष्टा भवति स सर्वतीर्थेषु स्नातः भवति स तेन स सर्व अश्वमेधादीनां याजकः भवति। तो एवं अर्थवादमात्रम् अनुसृत्य केचन वस्तुतः एव मंदहृदयाः ते एतान् त्रैगुरुसिद्धान्त प्रभृतीनाम् अपि मन्त्राणाम् उपदेशकं मन्यमानाः जायन्ते। तो पारंपर्यं भवति शिवादिगुरुवन्त पादुका क्रमेण। शिवः भवति भगवान् दक्षिणामूर्तिः अथवा
श्रीनाथः तस्यैव भगवतः सन्ति रूपत्रयं बुद्धीशानन्दनाथः षष्ठीशानन्दनाथः मित्रेशानन्दनाथः तेषां च पुनः प्रकाशविमर्शानन्दानन्दनाथः ज्ञानानन्दनाथः सत्यानन्दनाथादयः तदनन्तरं भवति स्वभावानन्दनाथ प्रतिभानन्दनाथ सोगानन्दनाथः येषां परम्परया येषां नवनाथानां परम्परया यज्ञायते नवाय नवरूपाय परमार्थस्वरूपिणे विद्यावतार संसिद्ध्यै स्वीकृतानेक विग्रह एक एव शिवः शिवादि गुरुवन्तपादुका क्रमेण सह विज्ञायते श्रीशिवाचार्यवर्याद्यां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् अनया क्रमेण अनया रीत्या येन मन्त्रः ज्ञातं तस्यैव भवति सिद्धिः तत्र कार्यकरी तर्हि विद्या भवति नो चेत् केवलं तत्र केवलं वाग्विलासः वाचां विलासमात्रम् अन्यच्च भवबन्धविमोक्षणी जायते भवबन्धः तस्मादेनं साधकं मोचयति परमानन्दलक्षण परमशिवसमरसी भावं प्रयच्छति इति भावात् विद्यया अस्मिन् ऐहिकेऽपि विषये कार्यकरी भवति और अन्ते मोक्षस्य प्रापिका मुख्यस्तु सा विद्या या विमुक्तये इति उक्त्या सा विद्या मोक्षार्थं भवति मुख्यं प्रयोजनं मोक्षः पारम्पर्येण शिवादि स्वदेशिकपर्यन्त गुरुपारम्पर्येण विच्छिन्न परंपराया मंत्रः ज्ञातः मंत्रः कार्यकारी न भवति पारंपर्यं तु त्रिप्रकारम् परंपरा भवति गुरु दिव्योगानां सिद्धोगानां मानवोगानां परंपरा त्रिप्रकारम् विद्यायां सन्तानद्वयमस्ति कामराज सन्तान लोपामुद्रा सन्तानश्च प्रतिपक्षधारा विद्याया सकील निष्कील वेदन सन्तानद्वया आयतिः सन्तानद्वयापत्तिः आयतिः तयोः कामराजसन्तानः सकीलविद्यानुबन्धी विच्छिन्नश्च तो येषां मते यतो हि असौ विद्यानन्दनाथः शिवानन्दनाथः यस्य ऋजुविमर्शिनीकारः शिवानन्दनाथः आदिविद्यायाः पारम्परिकः अतैव अस्य मते सकीलविद्यानुबन्धी विच्छिन्नश्च विच्छेदो नाम पारंपर्य वियोगः सकीलविद्यायाः कार्यविद्यायाः पारंपर्यं विच्छिन्नं इतरो निष्कीलविद्यानुबन्धी लोपामुद्रा अगस्त्यादिपरिगृहीतत्वात् अविच्छिन्नश्च लोपामुद्रा विद्या एव इदानीम् अविच्छिन्नपरम्परातः प्राप्यते इति अस्य यतो हि असौ अस्य ग्रन्थकारः शिवानन्दनाथः स्वयं अस्यैव पारंपरिकः अतएव सर्वो जनाः स्वमतं बहुकुरुते परमतम् असत्कुरुते अतएव अनेन कार्यविद्या विच्छिन्ना इति प्रतिपादितं तत्र दिव्यौघः सप्तभिर्गुरुभिर्मुद्रितः सिद्धौघश्चतुर्भिः तो सप्तविद्या तत्र कामराजविद्यायाः सप्तगुरवः सन्ति यत्र विच्छेदो पारम्पर्यवियोगः इतरो तत्र दिव्यौघः सप्तगुरवः दिव्यौघः भवन्ति सिद्धौघः चत्वारि सन्ति मानवोऽस्तु अपर्यन्तो अपि ऋजुविमर्शिनी कर्तृवधि महागुरुभिरष्टभिः स्थापितः तत्र दिव्यक्रमः अग्रे वक्ष्यति दिव्यौघ सिद्धौघ मानवौघ इति प्रकाशानन्दनाथ विमर्शानन्दनाथ इत्यादि रीत्या मध्यस्थानगतो मध्यत्रिकोणे त्रिकोणस्य पृष्ठे रेखात्रयं विलिख्य एकैकस्मिन् दिव्यौघ सिद्धौघ मानवौघ इति एतेषां स्थानं भवति एतेषां समर्चनं भवति समस्तविद्याविधेय महात्रिपुरसुन्दरीदेवी विवृष्टरूपो महाप्रकाशरूपः तत्र परमानन्दलक्षणः शिवः प्रथमः गुरुः अस्य गुरुः श्रीचर्यानाथ इति संज्ञा अस्य गुरुः प्रथम गुरुः शिवस्य गुरुः नहीं अस्य शिवरूप गुरोः चर्यानाथ इति संज्ञा स एव चर्यानाथः श्रीविद्यानन्दनाथः
सा च भिन्ना स च स्वभिन्ना ये विमर्शाख्या ये स्वशक्त्यै कृतादौ प्रथमो भवति देशः। अत्राभियुक्तवचनं त्र्यश्रान्तौड्डपीठस्था महात्रिपुरसुन्दरी। त्र्यश्रान्ते त्रिकोणस्य उड्यानपीठे महात्रिपुरसुन्दरी स्थिता। अदृष्टविग्रहा स्वान्तविदिता पराकर। तस्य अदृष्टविग्रह तत्र अदृष्टविग्रह नाम तत्र लिखितम् एकस्मिन् स्तोत्रे परमशिवदृङ्मात्रविषय। भगवत्याः सौन्दर्यमाधुर्यलावण्यम् इति वस्तुतः केवलं परमेश्वरस्य दृङ्मात्रं परमेश्वरेणैव अधिगन्तुं शक्यते, द्रष्टुं शक्यते। इतरेभ्यः अणुभ्यः अदृष्टविग्रहः स्वान्तरुदिता स अभ्यन्तरे नादात्मना उदित। परमाकला अस्वराकारतां प्राप्ता। अस्वराकारताम् अनचिवर्ज्य अनचकरहिता। यथा आकार चक अकार अयु री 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 रिग अयु अयोन री रिग ए आई ओ औच इत्यादि अयोन री रिग ए औच इत्यादि एषु प्रत्याहारेषु सर्वेपि स्वराः समाविष्टाः। तो अकारम् आरभ्य चकार अर्थात् अनचकम् अनचकरूपा भवति अस्वराकारता। तादृशम् आकारतां प्राप्ता त्र्यश्रृङ्गेन मध्यगा। एक एव प्रकाशाख्यः परः कोऽपि महेश्वरः तस्य शक्तिर्विमर्शाख्या सा नित्या गीयता गीयते बुधैः। तो सही प्रकाशः एकः। तदनन्तरं मध्यस्य अग्रकोणगत कामरूपपीठस्थितवाग्भवबीजा अविधेय कामेश्वरी देवी विमृष्टरूप श्रीमदोट्टाननाथ उड्डाणनाथ देवः त्रेतागुरु। त्रेतायाम् उड्डाणनाथः यत्र शिवः कृतयुगिनः त्रेतायां भवति उड्डीशानन्दनाथ। तत्र उड्डनाथ इति किं भवति नामैकदेशग्रहणे नामग्रहण इत्यरीत्या भीमसेनः भीमः भवति। तद्वद उड्डनाथः भवति उड्डीशानन्दनाथः। अत्र अभियुक्तवचनं त्र्यस्राग्रकोणगाया सा कामेशी कामपीठदा। कामपीठान्तरवर्ती वर्धिनी कामेश्वरी मध्यत्रिकोणं मूलत्रिकोणे तेषाम् अत्र द्विधा परम्परा वर्तते। एकस्मिन् तु त्रिकोणस्य पृष्ठभागे रेखात्रयं विलिख्य एकः वर्तते आजी रामसुलै रेखात्रयं विलिख्य तेषु दिव्योगमानभोग सिद्धौघानाम् अर्चनं क्रियते। द्वितीयः तत्र त्रिकोण इव मूलत्रिकोणे महाकामेश्वरी महावज्रेश्वरी महाभगमालिनी इत्यादीनां सह एव कामेश्वरी येषां सा एव उड्डीशानन्दनाथ षष्ठीशानन्दनाथ और अपरः मित्रेशानन्दनाथ इति मध्यत्रिकोण दक्षिणादिभागेषु एतेषां सिद्धानां पूजनं क्रियते। अर्थात् त्रेतागुरुः उड्डीशानन्दनाथः, द्वापरगुरुः षष्ठीशानन्दनाथः और कलिगुरुः मित्रेशानन्दनाथः। योनि विद्या जी के वो भी स्पष्टं न भवति क्यों? जी उपवत्तं भवति। मध्यस्त्र्यश्रोत्तरकोणगतपूर्णगिरिपीठस्थितशक्तिबीजाविधेय भगमालिनी देवी विनुष्टरूप श्री मित्रेशानन्दनाथ। अत्र आनन्दनाथपूर्वकाः भवन्ति अस्मत्परम्परायाम् अविधानानि। अत एव मित्रेशनाथ इत्यपि मित्रेशानन्दनाथ एव मित्रेशनाथ इति पदेन मित्रेशानन्दनाथ इति ऊहनीयम्। अभियुक्तवचनं त्र्यश्रस्य उत्तरपीठस्था भगेशी पूर्णपीठदा। संकेतपद्धतिः श्रीविद्याया कश्चित् तो प्रामाणिकः ग्रन्थः वर्तते तया रीत्या। मित्रेशदेवः कलियुगासौ भगवतीं लोपामुद्रां भगवन्तम् अगस्त्यं च महातपः पुण्यमिथुनमनुगृहीतवान्। त्वत्र मित्रेशानन्दनाथस्य पुनः सैव मित्रेशानन्दनाथः त्रेधा विभक्तः। स्वभावानन्दनाथः, प्रतिभानन्दनाथः, सुभगानन्दनाथः। तो साक्षात् मित्रेशदेवः मित्रेशानन्दनाथः कलियुगादौ लोपामुद्रां भगवतीं और अगस्त्यं च अनुगृहीतवान्। मतान्तरे लोपामुद्रा पूर्वमेव लोपामुद्रा विद्यायां दीक्षिता आसीत् और तदनन्तरं अगस्त्यम् अपि सा तया एव
दीक्षितः इति क्वचित् कथानकं वर्तते। एतत् सप्तकं दिव्योगसन्ततम्। एतेषां भवति दिव्यौघः। शक्तिगर्भात् प्रोच्चलन्तं हृदग्रन्थिप्रवेदकं देदीप्यमानं जिह्वाग्रेत् वाग्भवं समुद्धरेत्। कामपीठे सिता बाला कामतत्त्वप्रबोधिका स्मरणात् देशिकेन्द्राणां वाग्विलासप्रदायिका। कामबीजस्य फलम् अपि वाग्विलास एव भवति। द्रावणात् पाशजालस्य मोदनात् मुद्रापीठमिति प्रोक्तं कामरूपं नमाम्यहम्। एष बालस्य मित्रस्याधिकारः। प्रसिद्धा ओलत्रयाभिमानिता। अत्र बालस्य मित्रस्याधिकारः, तत्र बालमित्रस्य इति युक्ते ज्येष्ठमध्यबालकानां गुरवः एकस्मिन् तन्त्रे कलौ बालः गुरुः प्रोक्तः। गुरोः कलियुगे बालस्वरूपः भवति, द्वापरयुगे तरुणः युवकः, और त्रेतायां भवति प्रौढः, और तत्र कृतयुगे भवति वृद्धः। कंदाग्रकोणात् प्रोच्चैर्या स्फुरन्ती सततोदिता कामेशीं सर्वगां नित्यां गुरुरूपां नमामितां। ज्येष्ठमध्यमबालाख्यां चित्प्राणविषयात्मकां ओशमित्रीश संज्ञेयान् नौम्यहं सिद्धो। ओशमित्रा उड्डीषानन्दनाथ, षष्ठीशानन्दनाथ, मित्रीशान, तस्य संख्ये कूटाक्षरं भवति ओशमित्रीश संज्ञेया। अत्र उड्डानादिसिद्धानां नामार्याक्षरग्रहणम्। औ इत्यनेन औट्टस्य ग्रहणम्, इत्यने षष्ठस्य, ट इत्यने षष्ठस्य इति स्पष्टं नातिक्लिष्टं, सर्वेभ्यः स्वयमेव ऊहितुं शक्यते। लोके ऋषिरिति क्रोधं मुनिभट्टारकैः दुर्वासस इव अविधानम्। नौम्यहं सिद्धपुङ्गवान्। सिद्धेषु तत्र किमपि आगमस्य प्रथमः कौलिकानां प्रथमं देशिकं क्रोधमुनिं नौमि। प्रथमः देशिकः कौलानां कौलमते दुर्वाससः एव सर्वादौ तत्र भगवतः शिवेन भगवान् दुर्वासा एव एति अत्र आचार्यत्वे नियोजितः। प्रथमं दैशिकं कौलानाम्। इत्तदिदं तृतयङ्कारिभेदे ओलातृतय अपोलितृतय निरूपणे ओलि गायत्र्यां स्पष्टं जायते। दुग्धनाथाय विद्महे दुर्वाससे धीमहि तन्नः कौलिः प्रचोदयात्। येषां गायत्री अपि वर्तते। षष्ठनाथाय विद्महे श्रीकुमाराय धीमहि तन्नो लक्ष्मीः प्रचोदयात्। मित्रनाथाय विद्महे श्रीकण्ठाय धीमहि तन्नः कुक्षिः प्रचोदयात्। दुर्वाससः सुब्रह्मण्यमहादेवा लौकिके। एतेषां पूजानां गुरुमुखात् पूजानाम् एतेषां पूजनम् एतेषां पूजनं गुरुमुखादेव अवगन्तव्यं, न पुनः पुस्तके लेख्यम्। अत एव अनेन श्री शिवानन्दनाथमहाभागेन न लिखितम्। एते व्यापिनी समनोरमन्यपरपर्यायाः। तत्र वैवस्य रहस्येपि अस्माभिरधीतं। व्यापिनी भवति गुरुवक्त्रं भवति समनि उन्मनि, शिष्यकरणं भवति व्यापिनी। यः शिष्यः शिष्यं गुरुः व्यापिनी समनी अवस्थां प्रापयित्वा स्वतः उन्मन्याम् अवस्थितः सन् शिष्ये शक्तिपातादि संचारं करोति। एते व्यापिनी समनोन्मन्यपर्यायाः शृङ्गाटकत्रिरेखाभिमानिनस्तत्र सन्निहिताः चतुर्धमिथुनरूपं कामेश्वर कामेश्वरी रूपं प्रकाशविमर्शमयं शृङ्गाटकमध्यस्थबिन्दुरूपम् बीजोच्छूर्ण विभक्त भागाकारमाश्रित्य स्थितं श्रीचर्यानन्दनाथ सिद्धक्रमो लिख्यते। लोपामुद्रागस्ताभ्यां कंकालतापसाचार्यो अनुगृहीतः। तेन धर्माचार्य लोपामुद्रा और अगस्त्य इति उभयोः कश्चित् कंकालतापसाचार्यः तत्र मन्ये स किमपि भोजनादिकं त्यक्त्वा कंकालप्रायः भविष्यति। अतएव तेन तस्य विधानमेव कंकालतापसाचार्यः इति जातः। तेन धर्माचार्य अत्र तु ये नाम एव भवति रेमूढा किमयं व्रतैव तपसा कायः परिक्लिश्यते। तेन धर्माचार्यो लघु
स्तुतिकर्ता अनुग्रहीतः। अगस्त्याभ्यां कंकालतापसाचार्यः, कंकालतापसाचार्यस्य शिष्यः धर्माचार्यः, धर्माचार्यस्य धर्माचार्येण कयाचित् मुक्तकेशिनी नाम योगिनी अनुग्रहीता। तस्याः उपरि शक्तिपाद इत्यदीक्षिता मुक्तकेशिनी तस्तयाः अस्मद्गोत्रमहत्तरः। अस्मद्गोत्र नाम शिवानंदनाथस्य गोत्रे प्रसिद्ध बहुवपादानो भोजदेव दृष्टचमत्कारो महादेशिकप्रवरः श्रीमान् दीपकाचार्यो दण्डकर्ता अनुग्रहीता। दण्डककर्ता ये दीपकाचार्येण त्रिपुरसुन्दरी दण्डकं लिखितम्। अस्य द्वित्राः श्लोकाः कस्यचित् शिवः वा शिखा वा इति निर्णेतुं दीपकाचार्यस्य दीपकाचार्य एव दीपकलानाथः दण्डककर्ता अनुगृहीतः। एतच्चतुष्टयं सिद्धौ संज्ञितम्। तो अनेन स्वमुद्रा स्वकीयम् अत्र लिखितम्। अस्माकं मते तु भवन्ति महाषोडशी क्रमे भवन्ति प्रकाश विमर्श आनंद ज्ञान सत्यपूर्ण स्वभाव प्रतिभान सोगान दिव्यौ सिद्धौ मानवो भवन्ति। दिव्यौघा सिद्धौघा भवन्ति व्योमेश्यं वा व्योमगां वा व्योमकच्चारिण्यं वा व्योम व्योमस्थापा आदिनाथ अनादिनाथ नामयनाथ अनंतनाथ एता आहत्य भवति चिदाभास व्योमां वा भवन्ति दिव्यौघ सिद्धौघा। दिव्यौघाः मानवौघाः भवन्ति अस्माकं उन्मन्यानंद समन्याक उन्मन्यानंदनाथ इत्यादि आरभ्य बिंद्वाकाशा उन्मन्याकाशानंदनाथम् आरभ्य बिंद्वाकाशानंदनाथ पर्यन्ता। तदनन्तरम् अस्माभिः परमानंदनाथ इत्यादि आरभ्य सप्तगुरवः अन्ये सन्ति। दिव्यं सिद्धत्रयं पूर्वं दंपती च तदक्रमात् लोपामुद्रा तथागस्त्याभ्यां कंकालतापसः इति पठितम्। तत्र दीपकाचार्यस्य औरसः पुत्रः दीपकलानाथस्य धर्माचार्येण मुक्तकेशी नाम काचित् महिला दीक्षिता। अया मुक्तकेश्याः दीपकनाथश्च दीपकेन महात्मना तेन अन्यः तस्य स्वकीय दीपकाचार्यः मन्ये योगी गृहस्थ योगी आसीत्। औरसः पुत्रः संकेतपुंज प्रकाशको जिष्णुदेवस्तेन अनुगृहीतः। संकेतपुंज प्रकाशः तेन जिष्णुदेवः तेन मातृगुप्तः प्रभाकर गुरुः इतः अग्रेभ्यः आनंदनाथ इति उपाह्वः न स्वीक्रियते। अवलोकितस्तेजोदेवः तेनेक्षितो मनोजदेवः तेन दृष्टः कल्याणदेवः तेन संभावितः रत्नदेवः तेन अंगीकृतः श्रीवासुदेव महामुनिः तेन पुत्रीकृतः ऋजुविमर्शनीकर्ता शिवानंद महापुत्रीकृतः वासुदेव महामुनेः अपत्यं पुमान् शिवानन्दः न आसीत्। पुत्रीकृतः शिष्यीकृतः स्वाङ्गक्रीडन योग्यता वितरणात् यत्पुत्रको अहं कृतः तत्पुत्रकदीक्षायां पुत्रकदीक्षाम् अवाप्य पुत्रीकृतः इति पदं प्रयुज्यते। शिवानंद महायोगी एतदष्टकं मानवसंज्ञकम्। सर्वेषां पूजानां पूज्यवक्त्रात् यो श्रोतव्यं तत्र पूज्यवक्त्रात् गुरुवक्त्रात्। अत्र एकः कस्मिंश्चित् तन्त्रे अर्थात् ये श्रीविद्यार्णवतन्त्रे एक अनुग्रहः वर्तते। यस्य परम्परा विच्छिन्ना तेन सरस्वती वाग्भवमात्रेणैव वाग्भवबीजेनैव सर्वेषां गुरूणां परमगुरूणां परमेश्वरगुरूणां दिव्योगमानवो सिद्धौघानाम् अर्चना पूजनादिकं करणीयम्। अनादरे तु महान् दोषः। अनादरणे महान् दोषः। गुरु परमगुरु आदीन् आदरेण पश्येत। तदुक्तं भगवता महाव्यासमुनिना हृदस्य दातारमनुत्तरस्य निधिं निधीनां चतुरान्वयानां येनाद्रियन्ते गुरुवर्जनीयं पापान् लोकास्ते व्रजन्त्यप्रतिष्ठम्। अर्जनीयं गुरुं ये नाद्यैः नाद्रियते स तु ऋतं सत्यं ग्राहयति अनुत्तरं ग्राहयति और सर्वापि निधि चतुरन्वयानां निधीन् तत्र निधीन् विदरति शिष्यं प्रति
यदीदृशं गुरुं परमोदारं परमकारणिकं गुरुं ये नार्चयन्ति नात्रियन्ति ते अप्रतिष्ठानलोकान् प्राप्नुयुः। पिता माता तथैवान्यर्गुरुरात्मा च पञ्चमः यस्यैते पूजिता पार्थ तस्य लोका उभौ। येन माता पूजिता पिता पूजिता अग्नि पूजिता गुरुः पूजिता आत्मा पूजिता भावितात्मा यस्य यस्य एते पूजिताः यद्वा यस्य एते पूजिता यस्य एते पूज्या येन वा तत्र विभक्तिव्यत्ययेन येन एते पूजिता तस्य लोका ऐहिकम् अपि आवश्मिकम् अपि तस्य सुलभं भवति। अभियुक्तवचोऽपि लोकसाधारणैर्धर्मैः नावमान्यो गुरुशिव चतुश्चरण साधर्म्यादटप्यां मृगरारिव। यथा चतुश्चरण सामर्थ्या चतुः चरणं भवति ये चर्या इत्यादिकं तस्य चतुश्चरण इति अस्य ऊहाभ्यो अस्य चतुश्चरण साधर्म्यात् गुरुः अपि लोकसाधारणैः धर्मैः गुरुः शिवः शिववत् भवति तस्य अवहेलनम् अवमाननं तदानीमपि न कुर्यात्। कामराजा सन्तानेऽपि दिव्यपञ्चकं समानमेव इति तत्र स्पष्टं। स्वकीयं गुरुं गुरुपरम्पराम् अनुत्य इदानीं कामराज सन्तानेऽपि दिव्यपञ्चकं समानमेव। ततः पपकौकुकागदानां श्रीसंज्ञादिभ्यां सर्वान् पूज्य। ये पपकौकुकागदानां गदानंदनाथ और ये विमलानंदनाथ इत्यादि तेषां ससगपि मगनविधिसंज्ञान् विद्वान् सम्पूज्य न तो सुखादिविसंज्ञान् मानव गुरून् पूजयेत्। सुखादिविसंज्ञान् सुखानंदनाथ इत्यादि परानंदनाथ ये विसंज्ञान् मानव गुरून् सुखानंद अपरानन्दः इत्येतत् तारणीकुले तत्र भिन्ने कुले एतासां मानवगानां पूजनं भवति। यथा दीपसन्ताने श्रीमती लोपामुद्रागस्य पत्नी प्रधानभूता विनष्टसन्तानं पुनरुत्थाप्य प्रवर्तयति इति कृत्वा सा अत्र अनुक्तं यद्यपि गुरुपङ्क्तिसमाराधनस्थानं तथापि एतद्विद्याविषये शास्त्रान्तरोक्तं स्थानमादर्तव्यं तत् अभियुक्तोक्तिः प्राग् मध्ययोन्यो पुनरन्तराले सम्पूजयेत् प्राग् गुरुपादपङ्क्ति। प्राग् मध्ययोन्यो प्राग्योनि त्रिकोणस्य पूर्वे दक्षभागे वामकाले वामभागे और अन्तराले अभ्यन्तरे एवमङ्गविद्युद्धारस्तदाराधनं तत्स्थानं च तत्र लक्ष्मणासारनामगन्धे जातवेदसि भूतेषे यादुधाने समीरणे देवीमालु चतुर्दिक्षु क्रमात् हृदादिकं यजेत। तदक्कामीश्वरी नित्य इत्यादि नित्यानां प्रसक्तिः तदर्चा कथिता स्थानप्रकारौ सम्प्रदायतः तर्पणानि निवेदयेत् इत्यादि उक्त अन्यथानुपपत्या अर्घशुद्धि उपदिष्टा सा च शास्त्रान्तराद् आयाता। तो अत्र यद्यपि अर्घशुद्धि अर्घस्थापन इत्यादिकं नोपदिष्टं तथापि शास्त्रान्तरात् याचितमण्डनन्यायेन आगतः। तथा आवो आचार्या स्वच्छन्दभैरवे तन्त्रे यद्यपि इदमुदाहरितं तथापि इह समानत्वात् सिद्धान्ते वियुज्यते। लक्षणसारे अर्घशुद्धि कृतमण्डलपर्यन्ते हेतु यजनमारभेत् पशुवेश्मोषिताशु शुद्धिः शोधनाय अमृताय च इत्यादि सर्वं बाह्यतः इत्येतत् कुलचक्रकल्पनासूचनं पूजयेत् रात्रिसमये कुलाचारक्रमेण यः इत्येतत् कारणोपादान बीजम्। भवबन्धविमोचने एवं पारपर्येण सह विज्ञाय एवं अवगता त्रिपुरी विद्या शब्दतो अधिकता अर्थतो विज्ञाता च संसारबन्धात् साधकं मोचयति इत्यः अस्याः संसारमोचकत्वे युक्तिम् आह संस्मृत्य इति। पापहरिणी पापं पुण्यापि उपलक्षणं तत् ब्रह्मविद्या पातकानि पुण्यानि च विनाशे। यदा पुण्यस्यापि फलादि रूपेण फलादिजनकत्वेन बन्धहेतुत्वं तथैव पाप्मनामपि अतैव ब्रह्मविद्या पातकान्यपि नाशयति पुण्यान्यपि नाशयति।
तो पापहरणी इत्युक्ते सति पुण्यम अपि हरति। परमार्थविद पुण्य पापी न स्पृश्यते। तर्हि ये हुई आचमनादि मंत्रे पुण्यम जो मे स्वाहा पापम जो मे स्वाहा इत्यादि भी पाप पुण्य वयो यदो तत्र लिखितं महाभारते तत्र लिखितं पाप लिखितं अपुण्य पुण्यो परमे यम पुनर्भव निर्भयाः शांता संन्यासिनो यान्ति तस्मै मोक्षात्मने नमः। तो प्रप विद्या पातकानि अपि नाशयति पाप और पुण्यानि अपि नाशयति किन्तु अत्र लोकरूढ्या पाप्मामेव पाप्मनामेव तावत् उल्लेखः कृतम्। अस्मात् अग्रे श्वः अध्येष्यामः। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थावभास।